योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासक्षेत्रस्य एतस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं श्रावणमासे कृष्णपक्षे सप्तम्यां भृगुवासरे एतदनुसारम् ऑगस्ट मासस्य 15 दिनाङ्के 25-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा स्वातन्त्र्यपर्वणः शुभकामनां प्रदाय मङ्गलाचरणपूर्वकं पुनरेकवारं वयं मिलित्वा मङ्गलमयीं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र भगवत्पादाः अहं पदार्थं निरूपयन्ति। त्यजाभिमानं कुलगोत्रनाम रूपाश्रमेष्वार्द्रशवाश्रितेषु लिंगस्य धर्मानपि कर्तृतादींस्त्यक्त्वा भवाखण्डसुखस्वरूपः। अत्र श्लोकेऽस्मिन् पूर्वार्धः अस्माभिः विलोकितः। यत्र एकं क्रियापदमस्ति त्यज, तद्वद् उत्तरपदेपि एकं क्रियापदमस्ति भव। उभयमपि लोटि अस्ति। लोट्लकारे आज्ञार्थकाले मध्यमपुरुष एकवचनत्वेन क्रियापदद्वयं त्यक्त्वा भव। किं त्यक्त्वा किं भव? तर्हि अभिमानं त्यक्त्वा आत्मसुखी भव, अखण्डसुखस्वरूपः भव। भूसत्तायां भूधातोः यदा प्रयोगः भवति तदानीं प्रायः प्रथमा विभक्ति एव भवति। अतः अत्र अखण्डसुखस्वरूपः भव इति उक्तम्। अखण्डसुखस्वरूपः अर्थात् अहं पदार्थयुक्तः
परमानन्दयुक्तः त्वं भव। एतस्य एकः अर्थः भवति त्वं भव अर्थात् अहमस्मि, अहम् आनन्दस्वरूपः अस्मि, त्वं भव। गुरोः तदेव कार्यं भवति। यदि गुरुः आनन्दे भवति चेत् आनन्दानुभवं कारयति, गुरुः शान्त्यां भवति चेत् शान्त्याः अनुभवं कारयति, गुरुः प्रेम्णि भवति चेत् प्रेम्णः अनुभवं कारयति। एवं च यत्र यत्र प्रायः उत्तमपदार्थानां संसर्गेण तस्य अनुभूतिः अनुभवः वा भवेत्, एवं च सा एव अनुभूतिः पुनः कारणीया भवेत्। भारतीयपरम्परायाः अध्यात्ममार्गस्य च इदं वैशिष्ट्यमस्ति। कश्चिदेकः उत्तमः पुरुषः उत्तमाम् अनुभूतिं करोति चेत् स एव उत्तमः पुरुषः अन्यमपि तामेव अनुभूतिं कारयति। स्वार्थी न भवति, स एव तत्र परायणः न भवति। किन्तु सत्पात्रं विलोक्य प्रायः एतत् सर्वं भवति। पात्रता प्रथमा प्रोक्ता, तदर्थं पात्रता आवश्यकी वर्तते। यदि योग्यता भवति, पात्रता भवति, प्रपन्नता भवति चेत् सा दशा आगच्छति, सा स्थितिः आगच्छति। चतुर्णां शिष्याणाम् आगता इति कृत्वा भगवत्पादाः तेभ्यः शिष्येभ्यः कथयन्ति एवं च प्रेरयन्ति। किन्तु यस्मिन् समये अध्यात्ममार्गे यस्य त्यागः कर्तव्यः अस्ति तस्मिन् समये एव यदि त्यागः भवति चेत् अनुभूतिः भवति। आदौ किमपि त्याज्यं भवति। मनुष्यरूपेण ये केचन दोषाः सन्ति तेषां दोषाणाम् अपाकर्षणं, निवारणं, निष्कासनं भवति, पश्चात् गुणानाम् आधानं भवति। तर्हि अत्र बाधकतत्त्वे द्वे स्तः। एकं बाधकतत्त्वमस्ति स्थूलशरीरं, द्वितीयं बाधकतत्त्वमस्ति सूक्ष्मशरीरं। पूर्वपदे स्थूलशरीरस्य चर्चा कृता। कारणं कुलं, गोत्रं, नाम, रूपम्, आश्रमः एतत् सर्वं स्थूलशरीरेण सह सम्बद्धं वर्तते। सूक्ष्मशरीरेण सह एतेषां सम्पर्कः अपि नास्ति, सम्बन्धः अपि नास्ति, अस्तित्वमपि नास्ति एतेषां। यदि स्थूलशरीरमस्ति चेत् तस्य स्थूलशरीरस्य किमपि कुलं भवति, किमपि गोत्रं भवति, किमपि नाम भवति, तस्य रूपं भवति, तस्य कश्चित् आश्रमः भवति। तर्हि स्थूलशरीरस्य ये दोषाः सन्ति तेषु दोषेषु एतेषां पञ्चदोषाणां तत्र समावेशः भवति। तर्हि कुलप्राप्तिः उत्तमा, किन्तु तस्य अभिमानम् अनुत्तमम्, अधमम्, अयोग्यं, बाधकम् अस्ति। वा अभिमानः तस्य बाधकः वर्तते, बाधकः अस्ति। अहंकारः बाध्यः वर्तते। भगवत्पादाः अग्रे तु कदाचित् तस्मिन् विषये एव अधिकं प्रतिपादयन्ति यत् सर्वेषु दोषेषु यदि प्रधानः कश्चित् दोषः अस्ति चेत् सः अहंकारः अस्ति। अत्र अहं पदार्थस्य निरूपणे तत्रापि उपसंहारे भगवत्पादैः एतत् स्पष्टं क्रियते यत् अभिमानं त्यज, त्यजाभिमानं। किन्तु प्रश्नः भवति, मनुष्यः अभिमानं करोति, किन्तु कस्य कस्य अभिमानं कर्तुं शक्यते तानि स्थानानि अपि अत्र दर्शितानि सन्ति। कुलस्य अभिमानं कर्तुं शक्यते, गोत्रस्य अभिमानं कर्तुं शक्यते, नाम्नः अभिमानं कर्तुं शक्यते, रूपस्य अभिमानं कर्तुं शक्यते। एवं च चत्वारः आश्रमाः सन्ति चेत् चतुर्णामपि आश्रमाणाम् अभिमानं कर्तुं शक्यते। किन्तु एतत् सर्वं स्थूलशरीरेण सह सम्बद्धं वर्तते। अत्र एतत् सर्वम् आश्रितं, किन्तु
स्थूलशरीराश्रितम्। अत्र एकः अपि विषयः तादृशः नास्ति यस्य विषयस्य सम्पर्कः स्थूलशरीरेण सह न स्यात्। अर्थात् स्थूलशरीरस्य अभिमानं त्यज, एतावदेव वक्तव्यमासीत्। किन्तु पुनः कदाचित् कस्यचित् मनसि प्रश्नः समुत्पन्नः भवेत् यत् स्थूलशरीरस्य अभिमानं नाम किम्। अतः भगवत्पादैः अत्र स्पष्टता कृता यद् एतेषाम् अभिमानानां गणना स्थूलशरीरस्य अभिमानत्वेन भवति। अतः तत्याज्यं तत्यज, तदभिमानं त्यज, तमभिमानं त्यज। उत्तरपदे पुनः नूतनः कश्चित् एकः विषयः अर्थात् स्थूलशरीरात् भिन्नः विषयः वर्तते। तर्हि तत्र उक्तं लिङ्गस्य धर्मानपि कर्तृतादींस् त्यक्त्वा भवाखण्डसुखस्वरूपः। स्थूलशरीरस्य विषयप्रतिपादने समासभाषा प्रयुक्ता वर्तते। उपरि तु तथापि व्यासभाषा अस्ति, कारणम् अभिमानस्य बहवः प्रकाराः सन्ति। वस्तुतः शास्त्रेषु 8 अभिमानक्षेत्राणि दर्शितानि सन्ति। तत्र 5 क्षेत्राणि तु अत्र आगतानि। तद्विहाय कदाचित् पदस्य अभिमानः भवति। कस्मिंश्चित् पदे कश्चित् स्थितः वर्तते चेत् पुनः तस्य अभिमानः आगच्छति। पुनः धनस्यापि एकः अभिमानः भवति, तदत्र न दर्शितं, किन्तु शास्त्रेषु अभिमानस्य यत्र यत्र चर्चा कृता वर्तते, अहङ्कारस्य यत्र यत्र चर्चा कृता वर्तते, तत्र तत्र 8 प्रकारात्मकः अभिमानः भवति, अहङ्कारः भवति। तत्र 5 अत्र अध्यात्ममार्गे बाधकानि इमानि क्षेत्राणि स्युः। अतः भगवत्पादैः इमानि क्षेत्राणि निरूपितानि सन्ति। अध्यात्ममार्गे कश्चित् वने उपवने उपविष्टः अस्ति। यथा श्रीमद्भागवत महापुराणे 8मस्कन्धे एका कथा आगच्छति। एकः राजा भवति, तस्य राज्ञः कार्यमस्ति प्रजापालनं, किन्तु तद् राज्यं त्यक्त्वा वनं गत्वा तपश्चर्यां करोति। कश्चित् मुनिः ततः निर्गच्छति। अतः सः विचारयति एतस्य नृपस्य कार्यं प्रजापालनमस्ति, किमर्थं तपश्चर्यां करोति। शपति, शापं ददाति, त्वदीयं यत् कार्यमस्ति तत् कार्यं त्वया न क्रियते। तर्हि तपसः कदाचित् अभिमानः भवति। कश्चित् तपस्वी अस्ति चेत् सः तपस्वी तथा विचारयति मया एतावन्ति वर्षाणि तपः आचरितम्, अतः मादृशः अन्यः कश्चित् तपस्वी एतस्मिन् भूतले नास्ति। अतः तपसः, धनस्य, पदस्य, प्रतिष्ठायाः एतेषां सर्वेषामपि क्षेत्राणाम् अभिमानं कर्तुं शक्यते इति न कुर्वन्ति जनाः। मनुष्ये अभिमानः अस्ति वा नास्ति तद् ज्ञेयमस्ति चेदेकवारं किमपि उन्नतं पदं ददातु, एवं च पश्चात् तत् पदं पुनरेकवारं स्वीकुर्वन्तु। पश्चात् तस्य मनस्थितिः कीदृशी भवति तेन ज्ञानं भविष्यति यदि तस्मै पदाय तस्य कियान् अभिमानः आसीत्। तद्वत् यदा सः धनाढ्यः भवति चेत् मदः, अभिमानः, अहङ्कारः आगच्छति। कारणं लक्ष्मी विनम्रभावेन आगच्छति चेत् सा एव नारायणस्य कृपा वर्तते, नान्यथा प्रायः मदोन्मत्ता एव भवति, अहङ्कारपूर्णा एव भवति। पुनः सः विचारयति कोऽन्योऽस्ति सदृशो मया, एतस्मिन् भूतले मादृशः अन्यः धनिकः कः अस्ति। अन्यस्य धनं दृष्ट्वा यदि अस्माकं मनसि विचारः आगच्छति यद् मम पार्श्वेपि एतावत् धनं भवेत् चेद्वरं, चेत् सः धनलोलुपः अस्ति। पश्चात् यदि सः जनः धनं प्राप्नोति, धनी भवति, धनवान् भवति, मदपूर्णः भवत्येव, अहङ्कारः आगच्छति एव। किन्तु शास्त्रं कथयति विद्याविवादाय धनं मदाय शक्तिः परेषां परपीडनाय खलस्य साधो विपरीतमेतद् ज्ञानाय दानाय च रक्षणाय।
विद्यायाः अभिमानः भवति। अन्यानि यानि क्षेत्राणि सन्ति अभिमानस्य अहङ्कारस्य तत्र विद्या अपि आगच्छति। कश्चित् विद्यावान् अस्ति चेत् विद्यायाः अभिमानः। तर्हि अत्र उक्तं विद्या विवादाय नास्ति, अभिमानाय नास्ति, विद्या ज्ञानाय अस्ति। यदि अस्ति चेत् दातव्या, अन्यस्मै दातव्या, योग्यतां विलोक्य दातव्या। धनं मदाय, धनमस्ति किन्तु मदः अपि अस्ति। तर्हि दुर्जनस्य इदं लक्षणं यद् विद्या अस्ति चेत् विवादं करोति, शास्त्रार्थं करोति, धनमस्ति चेत् मदं करोति, अभिमानं करोति। शक्तिः परेषां परपीडनाय, सः बलवान् अस्ति किन्तु अन्यं पीडयति, किन्तु बलवान् अस्ति किन्तु अन्यस्य सहायं करोति, दुःखं नाशयति। खलस्य एतत् सर्वं विद्या विवादाय, धनं मदाय, शक्तिः परेषां परपीडनाय, एतत् सर्वं खलस्य विपरीतं साधोः। एतस्माद् विपरीतमस्ति साधोः। ज्ञानाय विद्या, दानाय धनम्, एवं च परपीडनाय, ज्ञानाय दानाय च रक्षणाय, अन्यस्य रक्षां कर्तुं स्वबलप्रयोगं करोति सः सज्जनः, सः साधुः, सः उत्तमः जनः। तर्हि विद्यायाः अपि अभिमानः भवति, पदस्यापि, प्रतिष्ठायाः अपि, तपसः अपि अभिमानः भवति। शास्त्रेषु तदर्थमपि बहूनि उदाहरणानि सन्ति। तपश्चर्यां कृत्वा मादृशं तपः केनापि अद्यावधि नाचरितं, तस्य पुनः एकः अभिमानः, अहङ्कारः। तर्हि आहत्य एवं प्रकारेण स्थूलशरीरेण सम्बद्धाः बहुविधाः अहङ्काराः सन्ति। स्थूलशरीरेण सह सम्बद्धाः। विद्यावान् अस्ति, विद्यायाः अभिमानः अस्ति, किन्तु यावत्कालपर्यन्तं स्थूलशरीरमस्ति तावत्कालपर्यन्तं, पश्चात् अहङ्कारं कर्तुं न शक्यते। धनमस्ति किन्तु कियत्कालपर्यन्तं, यावत् तस्य स्थूलशरीरमस्ति तावत्पर्यन्तं, तस्मिन् पिण्डे प्राणाः सन्ति तावत्पर्यन्तं। पश्चात् सः अपि जानाति धनानि भूमौ, पशवश्च गोष्ठे, भार्यागृहद्वारि, जना श्मशाने, देहश्चितायां परलोकमार्गे कर्मानुगच्छति जीव एकः इति भोजप्रबन्धे। तर्हि अहङ्काराः विविधाः भवन्ति। तत्र पञ्चविध अहङ्काराः अत्र भगवत्पादैः निरूपिताः। अन्येषाम् अस्माभिः ग्रहणं कर्तव्यम्, अध्याहारेण स्वीकृतिः कर्तव्या। यद् अन्यानि अपि क्षेत्राणि सन्ति, येषां क्षेत्राणाम् अभिमानः भवति, भवितुमर्हति। यथा विद्यायाः, धनस्य, पदस्य, नाम्नायाः, मनुष्यस्य नाम्ना अस्ति, प्रतिष्ठा अस्ति चेत् तस्यापि एकः अभिमानः भवति। यद् मम पार्श्वे भवतु धनं नास्ति, विद्या नास्ति, किन्तु मम नाम्ना अस्ति, मम प्रतिष्ठा अस्ति, कियत्कालपर्यन्तं स्थूलशरीरमस्ति तावत्पर्यन्तमपि आजीवनं न भवति तत्सर्वं। यदा कदापि परमात्मा इच्छति, रामचरितमानसे लिखितमस्ति, षट् पदार्थाः तादृशाः सन्ति, भगवतः कृपाप्रसादेनैव एतत् सर्वं भवति। तत्र अस्ति एकं यशः, अर्थात् यशः अपयशः, मानं सम्माननम्, अवमाननम् अपमाननम्, एतद्द्वयमपि। तद्वत् द्वयोः एकस्मिन्नेव समावेशः भवति। धनलाभः, धनहानिः, जन्म मृत्युः, एतत् षट्कम् ईश्वरः यदा यत्र यस्मै दातुम् इच्छति तदा तत्र तस्मै ददाति। अस्माभिः विचारः क्रियते, यदि मनुष्यः यशलोलुपः अस्ति, यशोभिलाषी अस्ति, किन्तु यशः न प्राप्नोति, किन्तु यदि परमात्मा इच्छति मया यशः दातव्यः अस्ति एतस्मै चेत् सः एकस्यां रात्र्याम् एव प्रसिद्धः भवति। पुनः ईश्वरः विचारयति, यशोलिप्सा अधिका सञ्जाता वर्तते, इदानीं यशोलिप्सायाः नाशः कर्तव्यः भविष्यति चेत् पुनः अपकीर्तिमपि कारयति। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां, सम्भावितस्य चाकीर्तिर् मरणादतिरिच्यते, भगवद्गीतायां प्रोक्तं। तर्हि पुनः अकीर्तिमपि कारयति।
किमर्थम् एतत् सर्वं परमात्मा तत्र उपविश्य करोति? यदि सम्यक् प्रयोगः क्रियते, यशः प्राप्तं किन्तु अन्यस्य कल्याणाय पुनः तस्य यशसः प्रयोगः कृतः चेद् वरं, किन्तु अभिमानः अहङ्कारः आगतः यशसा चेत् परमात्मा पुनः यशः नाशयति, सः इच्छति चेत्। तद्वत् धनमपि तथैव वर्तते। परमात्मा यदा यत्र यस्मै दातुम् इच्छति आकस्मिकः लाभः भवति, कदाचित् पुनः सः संहरति, स्वीकरोति, नयति, पुनः सः निर्धनः भवति। सत्यनारायणस्य कथायाम् आगच्छति, धनवान् सञ्जातः, साधुपुरुषः आगतः, परीक्षा कृता, किमस्ति? तृणं वर्तते, पर्णानि सन्ति, किमपि नास्ति। साधुपुरुषः कथयति तथैव भवतु। तर्हि एकस्मिन् क्षणे धनमागतं, द्वितीयक्षणे एव परमात्मा यदि लीलां करोति चेत् पुनः तद्धनं गच्छति। तद्वत् जन्म एवं च मृत्युः, एतत् सर्वमपि देवाधीनं ईश्वराधीनं वर्तते। अतः तदर्थं न याचना कर्तव्या न प्रार्थना कर्तव्या। परमात्मा यदा यत्र यस्मै दातुम् इच्छति तदा तस्मै ददाति। यशसः चर्चा वर्तते चेदपि तथैव अस्ति। श्रीकृष्णकरुणामृते एकः श्लोकः वर्तते, उत्तमः श्लोकः अस्ति। यशोदा विचारयति, यस्य श्रीकृष्णस्य अहं जननी अस्मि, यः श्रीकृष्ण लीलां कृत्वा यशः प्राप्नोति, अहं तु तस्य जननी अस्मि, मयापि एतावत् यशः प्राप्तव्यः भवति। किमर्थम् अहं यशोवती न भवामि? एवं च अयं यशः प्राप्नोति। तस्मिन् समये भगवान् श्रीकृष्णः कालक्रमेण उत्तरं ददाति। उर्व्यां कोऽपि महीधरो लघुतरो दुर्भ्यां धृतो लीलया तेन त्वं दिवि भूतले च सततं गोवर्धनो गीयसे। त्वां त्रैलोक्यधरं वहामि कुचयोरग्रेण तद्गण्यते। किं वा केशव भाषणेन बहुना पुण्यैर्यशो लभ्यते। मनुष्यस्य यदा पुण्यकर्माणि भवन्ति तदानीं सः यशः प्राप्नोति। नान्यथा यदा भगवता श्रीकृष्णेन गोवर्धनलीला कृता तस्मिन् समये श्रीकृष्णेन बहु यशः सम्प्राप्तं, किन्तु तस्मिन् समये पुनः इयं यशोदा विचारयति। किं विचारयति? अनेन कनिष्ठिकया गोवर्धनः धृतः, एवं च अयं यशोवान् सञ्जातः। सर्वत्र गिरिराज धरण की जय, गोवर्धन नाथ की जय, एतदेव भवति। तर्हि येन श्रीकृष्णेन गोवर्धनः धृतः स एव श्रीकृष्णः बलवान् बलिष्ठः तदा सञ्जातः यदा मम स्तनाभ्याम् अनेन दुग्धं पीतम्। यः श्रीकृष्णः गोवर्धनं धारयति तं श्रीकृष्णम् अहं स्तनेन धारयामि, किन्तु तथापि मम यशः नास्ति, एतस्य यशः अस्ति। एतादृशं किमर्थं भवति? परमात्मा यदा अभिलषति तदानीं यशः ददाति, दापयति च। श्रीमद्भागवत महापुराणेपि पंचमस्कन्धे प्रोक्तं वर्तते, यत् जडभरतः एव आसीत्, सर्वत्र तस्य अपकीर्तिः आसीत्, सर्वेपि परिहासं कुर्वन्ति तस्य, किन्तु भगवत्या महाकाल्या विचारितं यदयं तु ज्ञानीपुरुषः अस्ति, एतस्मै यशः देयं भवति चेत् सा महाकाली पुनः रघुगणः आगच्छति, तस्मै ज्ञानं दत्त्वा अयं यशोवान् भवति। तर्हि शास्त्रस्य फलश्रुतौ अपि किं कृत्वा यशो प्राप्तिर्भवति तदपि निरूपितं वर्तते। तर्हि यशसः अपयशसः धनस्य निर्धनतायाः जन्मनः मृत्योः षण्णामपि परमं कारणं वर्तते परमात्मा। यमेवैष वृणुते सतेन लभ्यः। उपनिषत्सु उपनिषद्वचनम् इदमेव अस्ति। यमेवैष वृणुते, सः यदा यत्र यस्मै यशः दातुम् इच्छति तदा तस्मै तत्र ददाति। अपयशः दातुम् इच्छति चेत् अपयशः, तद्वत् धनं दातुम् इच्छति चेत् धनवान्।
धनम अपहर्तुम इच्छति चेत् पुनः निर्धनः। एवं च जन्म मृत्योः विषये अपि परमात्मा एव तत्र कारणभूतः वर्तते। तर्हि अत्रापि यानि स्थानानि दर्शितानि सन्ति तेषु स्थानेषु कुलं गोत्रं नाम रूपम् आश्रमः। अत्र सांसारिकदृष्ट्या यदि किमपि अधिकं योजनीयमस्ति चेत् विद्यापि आगच्छति, धनमपि आगच्छति, पदमपि आगच्छति। एवं च अन्ते उक्तं मयि अभिमानः नास्ति, अयमपि एकः अभिमानः अस्ति। किन्तु एतत् सर्वम् अत्र निर्दिष्टानि पञ्चस्थानानि एवं च अन्यानि त्रीणि स्थानानि वा चत्वारि स्थानानि यानि सन्ति, येषां स्थानानां येषां औदार्येण येषां प्रभावेण मनुष्यः अहङ्कारी भवति तत्सर्वं स्थूलशरीरेण सह सम्बद्धं वर्तते। अष्टौ स्थानानि सन्ति वा नव स्थानानि सन्ति, किन्तु यानि स्थानानि सन्ति तानि सर्वाण्यपि स्थानानि स्थूलशरीरेण सम्बद्धानि सन्ति इति पूर्वपदे भगवत्पादैः प्रोक्तम्। इदानीम् उत्तरपदे कथयन्ति लिङ्गस्य धर्मानपि कर्तृतादीन्। अत्र लिङ्गस्य अर्थात् सूक्ष्मशरीरस्य, सूक्ष्मशरीरस्य एकं नाम अस्ति लिङ्गशरीरम्, तृतीयं च शरीरमस्ति कारणशरीरं, त्रिविधं शरीरं शास्त्रेषु प्रोक्तं वर्तते। उत्तमा इयमेका कल्पना अस्ति। कल्पना अस्ति नाम वास्तविकता अस्ति, किन्तु भारतीयपरम्परायां दार्शनिकपरम्परायाम् अस्माकम् अध्यात्मशास्त्रे यथा एतेषां शरीराणां वर्णनमस्ति तादृशं वर्णनम् अन्येषु अस्माभिः अन्यत्र न पठितम्। नान्यथा साहित्यं तु बहु विशालं विस्तृतं वर्तते, पाश्चात्यसाहित्यमपि भवति, किन्तु तत्र अस्माभिः एतादृशः विचारः न पठितः। यत् त्रिविधं शरीरं पंचमहाभूतेभ्यः निर्मितं शरीरम्, एतादृशः अपि विचारः, एतादृशी अपि संकल्पना अस्माभिः अन्यत्र कुत्रचित् न पठिता वर्तते। यत् पंचमहाभूतेभ्यः निर्मितमिदं शरीरं वर्तते, 84,00,000 योनयः सन्ति, सर्वेषु शरीरेषु परमात्मा समानरूपेण विराजते, वृक्षेषु वनस्पतिषु परमात्मनः वासः अस्ति। एतादृशाः ये केचन विचाराः सन्ति भारतीयसंस्कृतेः उत्तमाः इमाः संकल्पनाः सन्ति, अन्यत्र एतादृशं दर्शनं नास्ति। तर्हि अत्रापि त्रिविधशरीरस्य चर्चा कृता वर्तते। आदौ स्थूलशरीरस्य चर्चा कृता, पुनः इदानीं लिङ्गस्य इति शब्दप्रयोगेण सूक्ष्मशरीरस्य चर्चा अस्ति। तर्हि लिङ्गशरीरम् अर्थात् सूक्ष्मशरीरं, तस्य धर्मान् अपि त्यज अर्थात् त्यक्त्वा। तर्हि पुनः प्रश्नः भवति सूक्ष्मशरीरस्य के धर्माः सन्ति? तर्हि कर्तृत्वभावः भोक्तृत्वभावः इति सूक्ष्मशरीरस्य धर्मः धर्मौ वा धर्माः सन्ति। अतः अत्र उक्तं कर्तृतादीन्। अत्र कर्तृत्वशब्दप्रयोगेण पुनः आदीन् अध्याहारेण भवता अन्यत् सर्वमपि स्वीकर्तव्यमस्ति इति अत्र कथनस्य तात्पर्यम्। अर्थात् कर्तृत्वभावः अस्ति, भोक्तृत्वभावः अस्ति इति सूक्ष्मशरीरस्य धर्मः वर्तते। सूक्ष्मशरीरस्य धर्मः कः? तर्हि अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। किमपि कार्यं कृत्वा यदि मनुष्यः आभ्यन्तरजगतः वा आभ्यन्तरजगता विचारं करोति, यदिदं कार्यं तु अहं कृतवान्, मया कृतम्, अहं कृतवती, एवं च मम कारणेन इदं कार्यं जातम्, एतादृशः भावः सूक्ष्मशरीरे आगच्छति। तस्य सम्पर्कः सम्बन्धः बाह्यशरीरेण स्थूलशरीरेण नास्ति। सः तथा विचारयति, भवतु कदाचित् अन्यस्मै कथयति न कथयति इति भिन्नं, किन्तु सः स्वयं यदि विचारयति मनसि यदि एतद् मया कृतम्, अहं कृतवान् चेत् सूक्ष्मशरीरस्य अयं दोषः वर्तते। भगवान् कथयति अहङ्कारविमूढात्मा, सः मूढः अस्ति, सः अहङ्कारः अस्ति, कर्ता अहम् इति मन्यते। कारणं कस्यापि वस्तुनः कस्यापि कार्यस्य कर्ता मनुष्यः न भवति। अतः शास्त्रेषु प्रोक्तं वर्तते कर्ता कारयिता प्रभुः। सः सर्वं करोति, सः सर्वं कारयति। किन्तु इदं एतादृशं ज्ञानम्, इदं ज्ञानं केवलं दुर्योधने आसीत्, सुयोधने आसीत्। अतः सः उक्तवान् केनापि देवेन हृदि स्थितेन
यथा नियुक्तोऽस्मि तथा करोमि। कश्चित् देवः मयि स्थितः वर्तते, सः यत्किमपि कारयति तदहं करोमि। अतः एतस्य एकः अर्थः तादृशः भवति। भगवता दुर्योधनाय सुयोधनाय यः अभिनयः प्रदत्तः सः अभिनयः सुयोधनेन दुर्योधनेन बहु उत्तमतया कृतः। किन्तु यदा अर्जुनाय उक्तं यत् त्वया युद्धं कर्तव्यमस्ति चेत् सः कथयति अहं न करिष्यामि। किमर्थं न करिष्यामि? आचार्याः पितरः पुत्राः श्याला सम्बन्धिनस्तथा एतान् न हन्तुम् इच्छामि घ्नतोऽपि मधुसूदन। अहम् एतान् हन्तुं नेच्छामि। भगवान् कथयति त्वया एतेषां वधः न कर्तव्यः अस्ति, तदर्थम् अहमस्मि। किन्तु अर्जुनः तथा विचारितवान् यदहं करिष्यामि पश्चात् इयं प्रजा वर्णसङ्करा भविष्यति। तर्हि सर्वं तस्मिन् समये अर्जुनः विचारयति, कृष्णः कथयति त्वं कर्ता नासि न असि, एतस्य कार्यस्य एतस्य युद्धस्य अहं कर्ता अस्मि। तर्हि भगवान् तथा वक्तुं शक्यते। वस्तुतः अहं शब्दस्य प्रयोगकरणे परमात्मा एकः एव समर्थः वर्तते, अन्यस्य सामर्थ्यं नास्ति। अस्माभिः वक्तुं तथा शक्यते यद् अहं करोमि इति, किन्तु परमात्मा सर्वं करोति एवं च कृत्वा कथयति। सामान्यम् उदाहरणम् अस्माभिः प्रदीयते, सावधानेन श्रोतव्यं। किं तदुदाहरणम्? अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् अन्नम् अस्ति। कश्चित् मनुष्यः भुनक्ति, भोजनं निर्मातुं सः प्रवृत्तः भवति, भोजनं सः स्वयं करोति, किन्तु पश्चात् तस्य भोजनस्य पाचनात्मिका या क्रिया वर्तते सा क्रिया मनुष्यः न करोति, मनुष्येण न शक्या वर्तते सा क्रिया। परमात्मा कथयति पचामि अहम् अन्नं चतुर्विधम् अन्नम् अहं पचामि। अतः परमात्मा वक्तुं शक्नोति एकोऽहं बहुस्यां प्रजायै, अहम् एकः एव बहुविधानि रूपाणि गृहीत्वा प्रजायै बहुविधानि रूपाणि गृहीत्वा अहम् आगच्छामि चेत् वास्तविकरूपेण सः आगच्छति एवं च सः सर्वं करोति। अस्माभिः वक्तुं न शक्यते, अस्माकं सामर्थ्यं किं, वयं किं कर्तुं प्रभवामः वार्तां विहाय। सा वार्ता अपि अस्माभिः क्रियते इति न, सः परमात्मा कारयति इति कृत्वा भवति, नान्यथा वार्ता अपि न भवति। कदाचित् आश्चर्यं भवति यदि इदानीं तु तेषां मुखात् शब्दाः अस्माभिः श्रुताः निर्गताः, इदानीं साक्षात् मौनं वाणी कुत्र गता। श्रीमद्भागवत महापुराणे चतुर्थस्कन्धे उदाहरणं वर्तते। 5 वर्षीयः बालः ध्रुवः तपश्चर्यां कृत्वा विवक्षति, किन्तु मुखात् शब्दाः न निस्सरन्ति। तस्मिन् समये भगवान् नारायणः ध्रुवस्य कपोले ब्रह्मरूपस्य शङ्खस्य स्पर्शं करोति, ततः वाणी निस्सरति। तर्हि ईश्वरस्य इच्छां विना एकस्मिन् वृक्षे एकं पत्रमपि विचलितं चलितं वा न भवति इति न। अस्माकं मुखे या जिह्वा वर्तते सा जिह्वा अपि प्रवृत्ता न भवति यदि ईश्वरः नेच्छति चेत्। तस्य इच्छया वयं वदामः, वयं शृण्मः, नान्यथा यदा कदापि यत्किमपि भवितुमर्हति। यथा प्रसिद्धः श्लोकः वर्तते, मूकं करोति वाचालं। तर्हि तत्र परमात्मा यत्कृपा मूकं वाचालं करोति तत्र विपरीतमपि कर्तुं शक्यते। यदि परमात्मा कठोरकृपां करोति चेत् वाचालं मूकमपि करोति। केवलं मूकमेव वाचालं करोति इति न, वाचालं मूकमपि करोति। मूकं करोति वाचालं, पंगुं लंघयते गिरिं। यदि परमात्मा कृपां करोति चेत् पंगुः गिरिलंघनं कर्तुं शक्नोति, किन्तु यदि परमात्मा कठोर कृपां करोति चेत् मनुष्यः आसने उपविष्टः अस्ति, तस्मात् आसनादपि अवतरणं कर्तुं न शक्नोति। तादृशी स्थितिः सहसा आगच्छति। बहूनि उदाहरणानि अस्माभिः विलोकितानि सन्ति। इदानीं तु एतादृशी स्थितिः आसीत्, सहसा एव एतादृशं किमर्थं जातं? परमात्मना कठोरकृपा, स तथा इच्छति चेत् तथा करोति।
तो तथापि मनुष्यः किमपि कर्तुं न शक्नोति, तथापि मनुष्यः तथा विचारयति यदा सर्वमहं करोमि, मत्तः सर्वं भवति, मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय इति परमात्मा वक्तुं शक्नोति, अस्माभिः वक्तुं न शक्यते। अतः अत्र सूक्ष्मशरीराय एतत् सर्वं प्रोक्तं वर्तते। तर्हि कर्तृत्वभावः भोक्तृत्वभावः यः वर्तते सः कर्तृत्वभोक्तृत्वभावः अस्ति सूक्ष्मशरीरस्य। भगवत्पादाः कथयन्ति तं भावमपि त्यज। कर्तृत्वेनापि तव किमपि सामर्थ्यं नास्ति, एवं च भोक्तृत्वभावेनापि तव किमपि सामर्थ्यं नास्ति। अहं कृपां करोमि चेत् भोगान् भोक्तुं त्वं समर्थः भवसि। नान्यथा गृहे कदाचित् सुवर्णपात्राणि भवन्ति भोक्तुं, किन्तु वैद्येन उक्तमस्ति एतस्मिन् पात्रे सामान्यं वस्तु निधाय एव भोक्तुं शक्यते। उत्तमं स्वादिष्टं स्वादुभोजनं घृतकुल्या, मधुकुल्या, पयःकुल्या ये पदार्थाः सन्ति तान् पदार्थान् भोक्तुं त्वं न समर्थः। तर्हि तेषां सुवर्णपात्राणां किं बाहुल्यम्? एवं च एकः दरिद्रः अस्ति, यः मार्गे अस्ति, तस्य शरीरे रोगः नास्ति, तस्य पार्श्वे न रजतपात्रमस्ति, न सुवर्णपात्रमस्ति, न कांस्यपात्रमस्ति, तथापि स्वहस्ते सर्वं भोजनं निधाय सम्यक् प्रकारेण भुनक्ति। करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः। सः सम्यक् प्रकारेण भुनक्ति, खादति, आकण्ठं भुनक्ति, शरीरे रोगः नास्ति, सः भुनक्ति। पात्रं नास्ति, तथापि करपात्रं हस्ते अन्नं गृहीत्वा पूर्णतया सः खादति। एवं च यस्य विशालं भवनम् अस्ति, वैभवसम्पन्नः अस्ति, एवं च सुवर्णपात्राणि सन्ति, गृहे उत्तमपदार्थाः भोजनपदार्थाः निर्मिताः सन्ति, किन्तु शरीरं तादृशमस्ति यत् तान् पदार्थान् भोक्तुं सः न समर्थः। परमात्मा एव कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः ईश्वरः इति। तर्हि एवं प्रकारेण सूक्ष्मशरीरस्यापि ये केचन दोषाः सन्ति ते दोषाः अपि त्याज्याः। त्यज। एवं च आत्मबोधः, एवं च आनन्दान्वितः त्वं भव इति भगवत्पादाः कथयन्ति। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।